नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। प्रधानमन्त्री नरेन्द्रमोदी पेरिस् पैरालिम्पिक्तः प्रत्यागच्छन्तं भारतीयदलं स्वनिवासस्थाने मिलितवान्। भारतीयक्रीडकाः वैश्विकमञ्चे पैरालिम्पिक् क्रीडायां देशस्य कृते अद्यावधि सर्वाधिकपदकानि प्राप्य इतिहासस्य निर्माणं कृतवन्तः। अवधेयं वर्तते यत् पदकसारण्यां भारतेन 7 स्वर्णं 9 रजतं 13 कांस्यपदकैः सह आहत्य 29 पदकानि प्राप्य पदतालिकायाम् 18तमं स्थानं प्राप्तम्। रक्षामन्त्री राजनाथसिंहः जोधपुरे वायुसेनायाः बृहत्तमस्य बहुराष्ट्रीयसैन्याभ्यासस्य द्वितीयचरणस्य तरङ्गशक्तिः इति हेलिकाप्टर् प्रचण्डः सारङ्गः सूर्यकिरणः युद्धविमान तेजसः इत्येतेषां पराक्रमस्य साक्षी अभवत्। अस्मिन् अवसरे रक्षामन्त्री अवदत् यत् अस्य अभ्यासस्य उद्देश्यं देशस्य सैन्यक्षमतां प्रदर्शयितुं सहभागीदेशानां सहकार्यं सुदृढं कर्तुं च अस्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः स्विट्जरलैण्ड् देशस्य द्विदिवसीययात्रायां प्रस्थितः। सः स्विट्जरलैण्ड् देशस्य विदेशमन्त्रिणा सह समागमं कृत्वा द्विपक्षीयसम्बन्धान् अधिकं प्रवर्धयितुं प्रयासं करिष्यति। CIET NCERT इति संस्थया भारतस्य सर्वेषु राज्येषु शिक्षकाणां विविधगुणवत्तायुक्तानां पाठ्यक्रमसामग्रीणां निर्माणार्थं प्रथमचरणस्य प्रशिक्षणकार्यक्रमः सितम्बरमासस्य 19 दिनाङ्कात् 13 दिनाङ्कपर्यन्तम् आयोज्यते। अस्यां कार्यशालायां 19 राज्येभ्यः केन्द्रशासितप्रदेशेभ्यश्च सम्भवतः भारतस्य 300 शिक्षकाः प्रतिभागितां कुर्वन्ति। भारतीयसाम्यवादी दलस्य वरिष्ठनेता महासचिवः च सीताराम येचूरी वर्यस्य गुरुवासरे निधनं जातम्। सः 72 वर्षे अन्तिमश्वासं गृहीतवान्। सः बहुकालात् रुग्णः आसीत्। हिमाचलप्रदेशस्य राजधानी शिमलानगरस्य संजौलीनगरे स्थिते मस्जिदे अवैधनिर्माणस्य प्रकरणे नूतनं घटनाचक्रम् आगतम्। गुरुवासरे मुस्लिं कल्याणप्रमुखः मोहम्मद लतीफः संजौली मस्जिद् समित्या च आयुक्ताय भूपेन्द्रकुमारः अत्रि इत्यस्मै संजौली मस्जिदस्य अवैधनिर्माणं स्वयमेव दूरीकर्तुम् आवेदनं कृतवन्तौ। मुस्लिं पक्षतः मोहम्मद लतीफः अवदत् यत् हिमाचलं शान्तिप्रेमी राज्यमस्ति। एतादृशं युद्धम् अत्र न भवेत्। वयमिच्छामः यत् एषा शान्तिः भ्रातृत्वं च निरन्तरं भवतु। हिमाचल संस्कृत अकादमी हिमाचल सर्वकारः शिमलाद्वारा वर्ष 2024-25 इत्यस्य सत्रस्य कृते विद्यालयीयछात्राणां संस्कृतप्रतियोगितानां शुभारम्भः ऊना-जनपदात् अभवत्। ऊना-जनपदस्य राजकीये कन्या वरिष्ठमाध्यमिके विद्यालये ऊनायां 200 छात्रैः संस्कृतप्रतियोगितासु सहभागिता कृता। इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटसङ्केतं himsanskrit.com इति पश्यन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।